अद्य 25-द्विसहस्रतमस्य वर्षस्य सेप्टेम्बर् मासस्य 5. दिनाङ्कः। अत्र पवै मध्ये श्री अय्यप्पा विष्णु मन्दिरे अत्र तिरुवोणदिनस्य अलङ्कारान् पश्यतु। अद्य चिङ्गमासस्य मलयाळचिङ्गमासस्य तिरुवोणस्य दिनमेव, श्रावणोत्सवस्य दिनमेव। मलयाळजनानां कृते तु विशेष उत्सवः एव। अतः सर्वे मलयाळी जनाः एतस्य उत्सवस्य आघोषं कुर्वन्ति। महाबली इति नाम्ना महाराजा आसीत् केरळमध्ये। तस्य आगमनं सुतललोकात् अस्मिन् दिने भवति इति केरळजनानां विश्वासः अस्ति। एतस्मिन् दिने एव वामन अवतारं रूपेण महाविष्णुः आगत्य महाबली महाराजं सुतललोकं प्रति प्रेषितवान्। भूमितः मम प्रातःकाले मन्दिरागमनं न शक्यमासीत्। अतः एव सायङ्काले आगत्य मन्दिरदर्शनं कुर्वन् आसम्। एतादृशं सुन्दररूपेण एव मन्दिरस्य अलङ्कारं सर्वम् अत्र कार्यकर्तारः कुर्वन्तः सन्ति। मन्दिरस्य मुख्य कवाटे द्वारे सर्वम् एतादृशम् अलङ्कारम् अत्र कार्यकर्तारः कृतवन्तः सन्ति। बहु सम्यक् रीत्या अत्र सर्वम् अलङ्कृतमस्ति। मुख्यकवाटस्य दृश्यमहम् इदानीं दर्शयामि। अत्र पुष्परङ्गवल्लीम् अत्र कृतवन्तः सन्ति। तद् तिरुवोणदिनस्य विशेषता एव। चिङ्गमासस्य अत्तम् इति नक्षत्र आरभ्य 10 दिनानां कार्यक्रमः भवति। प्रतिदिनं विविध पुष्परङ्गवल्लीम् अत्र केरळजनाः एतस्य आघोषस्य कृते कुर्वन्ति। सायङ्काले जनाः न्यूनमेव मन्दिरे, किन्तु प्रातःकाले तु अहं दृष्टवान् बहवः जनाः आगतवन्तः इति मया श्रुतं। किन्तु मम पूर्वमेव उक्तवान्, मम हस्ते तावत् समयः न आसीत् प्रातःकाले आगन्तुम्। अत्र तु विशिष्टसमयमेव। अद्य तु विनायकचतुर्थ्यानन्तरम् अद्य 13 दिनाङ्कः। अद्य टीचर्स् डे इति अपि सेप्टेम्बर् 5 एव। अतः डॉक्टर् राधाकृष्णन् महोदयस्य जन्मदिनमस्ति। भारते तु
ग्रेगोरियन् कैलेण्डर् प्रकारेण टीचर्स् डे तदपि अद्य एव। तदनन्तरम् अद्य तु तिरुवोणमहोत्सवमस्ति। एतादृशं विशिष्टदिनमेव अद्य। Happy Onam.